शुभ मध्याह्न। उत्तर प्रदेश संस्कृत संस्थानं निरन्तरं समग्रे उत्तर प्रदेशे संस्कृतस्य प्रचाराय प्रसाराय च सन्नद्धम् अस्ति। अनेन आभासिक पटल माध्यमेन सञ्चालितायाः सरल संस्कृत संभाषण इति योजनायाः डिसेम्बर मासीयं प्रेरणा सत्रमिदं मान्य निदेशकस्य विनय श्रीवास्तवस्य अनुमत्या समायोज्यते। अत्र भवतां भवतीनां च सहृदयानां हृदयं स्वागतम् अभिनन्दनम्। सत्रस्य अस्य प्रेरणादात्री रूपेण प्रशासनिकः डॉक्टर दिनेश मिश्रः, निदेशकः विनय श्रीवास्तवः, योजना प्रमुखः भगवान सिंह चौहानः, संयोजनं ये अकुर्वन् सर्वेपि पदाधिकारिणः, प्रशिक्षण प्रमुखः श्री सुधीष्ट मिश्रः, योजना समन्वयकाः धीरज मैठाणी, दिव्यरञ्जनः, राधा शर्मा च अत्र वर्तन्ते। समेषामपि विद्यमानानां भवतानां भवतीनां च अहं स्वागतम् अभिनन्दनं करोमि। सौभाग्यमिदं यत् अद्यतनसत्रस्य अस्य वक्तृरूपेण समागताः संस्कृत समाराधने नित्यं निरन्तरं निमग्नाः श्रीमन्तः आचार्यः केशव चैतन्य शास्त्री महाभागाः अस्माभिः अद्य सम्प्राप्ताः सन्ति। सम्प्रति अहं महोदयानां परिचयम् अपि कारयामि। एते महोदयाः चिन्मय मिशन मध्ये आध्यात्मिक नेता अथ च अद्वैत वेदान्तस्य समर्थकाः वर्तन्ते। एते महोदयाः तन्मय चैतन्य नाम्ना अपि प्रसिद्धाः सन्ति। महोदयानां जन्मभूमिः तो नेपाल देशः अस्ति, किन्तु कर्मभूमिः भारतम् अस्ति। अस्मिन् समये महोदयाः हैदराबाद नगरे वसन्ति, अथ च तत्रैव स्वकीयं गुरुकुलम् अपि उद्घाटयितुम् इच्छन्ति। महोदयानां शिक्षा विषये वदामि चेत् चिन्मय मिशन मुम्बईतः महोदयायाः वेदान्तं स्वीकृत्य 2 वर्षपर्यन्तम् अध्ययनं कृतवन्तः। इतोपि चेन्नई विश्वविद्यालयतः दर्शनशास्त्र विषये अपि परास्नातकयाः चिन्मय मिशन मध्ये 8 वर्षाणि यावत् कार्यमपि कृतवन्तः। अतः यत्र तत्र आध्यात्मिक कार्यक्रमेषु महोदयानाम् उपस्थितिः भवति। अत्यन्तं सरलहृदाम् एतेषां महोदयानां सान्निध्यं प्राप्तवन्तः वयं सर्वे अत्यन्ताः सौभाग्यशालिनः स्मः। वयं करतलध्वनिनः महोदयानां स्वागतं कुर्मः। कार्यक्रमस्य आरम्भिके चरणे भारतीय संस्कृत्यानुसारणेन प्रप्रथमं वैदिक मंगलाचरणार्थम् अहम् अमरीश कुमार तिवारी महोदयम् आकारयामि। अमरीश महोदयः। सर्वेभ्यो नमो नमः। श्री सरस्वत्यै नमः। देख रहा हूं मैं उस नोट को निकाल रहा श्री गणेशाय नमः। श्री वेदपुरुषाय नमः। श्री सरस्वत्यै नमः। श्री गुरुचरण कमलेभ्यो नमः। हरि ओम आनो भद्रा
क्रतवो जन्तु विश्वतो दब्धासो अपरीता शपानो जाथा शादमिद्भिदे असन्नप्रायुवो रक्षितारो दिवे दिवे देवानां भद्रा सुमतिर्जुयतां देवानागुरातिरभिनो निवर्ततां देवानागुंशकमुपसेदिमा भयं देवान आयुः प्रतिरन्तु जीवसे तान् पूर्वयानि विराहुमहे भगं मित्रमदितिं दक्षमसि धन्न अर्जमाणं वरुणगुं सोममश्विना सरस्वती नः सुभगामयस्करत तन्नो वातो मयो भुवातु भेखजा तन्माता पृथिवी तत्पिता द्यौः तद्ग्रावाणाः सोमसुतो मयो भुवस्तदश्विना श्रीणुतं धिष्णिया जुवं माताम् सातिन्धियञ्जिन्वमवसेहुमहेभ्यं पूखानो जथा वेदसाम सद्विधे रक्षिता पायुरदब्धः स्वस्ताये स्वस्ति न इन्द्रो विद्रस्रवाः स्वस्ति नः पूखा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु पृखदस्वामा सुभञ्जावानो विदथे कुजग्मया अग्निजिह्वा मनवः सूरचक्षसो विश्वे नो देवा अवसागमन्निह भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुं सस्तानो बिर्बसेमहि देवहितं जदायुः शतमिन्नु शरदो अन्ति देवा यत्रा नश्चक्राजरसन्तनूनाम् पुत्रासो जत्र पितरो भवन्ति मानो मध्यारीरिखतायुर्गन्तोः अदितिर्द्यौरदितिरन्तरिक्षमदितिर्माता सा पिता सा पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वं द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोखधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि जतो यतः शमीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः ओम सुशान्तिर्भवतु भवतु सर्वेभ्यो नमो नमः हर हर महादेव धन्यवादः। अधुना संस्थानस्य गौरवगाथां संस्थानगीतिकां गातुं लक्ष्मी महोदयाम् आह्वयामि। लक्ष्मी महोदये। श्रुतिसार भार विचार हारं ग्राहयत् प्रतिपलमलम् जनमोहिनीं संवर्धयत् कविकुलकलम् ऋषिमुनि महापुरुषादिभूषित संस्कृतिं जनयत् श्रुतं संस्थानमेतज्जयतु भुवि उत्तर प्रदेश वसुधादि कवि कमनीय रचना सारकं गुडी मंदिरम्
भवभूति पंचम वेद भारत भाव भावन चंदिरम कवि कालिदास कला कलापम दर्शयत् कवि संस्कृतं संस्थानमेता जयतु भुवि उत्तर प्रदेशजमद्भुतम् प्राकृत कवित्व विकासकं मृदुपाली काव्य विभावकम् पुरुषार्थ पथ संसर्जकम् प्रादेशिकं गुरुदर्शकं भाषा प्रसारण धर्मलीनं लौकिकं बुद्ध भावितं संस्थानमेता जयतु भुवि उत्तर प्रदेशजमद्भुतम् योग प्रयोग पुरोहितादि सुराष्ट्र वैभव रक्षकं निद्रा निमीलित चक्षुषां द्रुतमेव नेत्र विमोचकम् साहित्य दर्शन मूल भीति नवीन गुण शोधकं संस्थानमेता जय प्रदेशजमद्भुतं संस्थानमेता जयतु भुवि उत्तर प्रदेशजमद्भुतम्। धन्यवादः महोदय। धन्यवादः भवत्यै अपि। अधुना सर्वेषाम् उपस्थितानां गीतमाध्यमेन स्वागतं कर्तुं गायत्री साङ्खलां भगिनीम् आह्वयामि। गायत्री महोदये। सर्वेभ्यो नमो नमः। एकं निवेदनमस्ति, कृपया मुखदर्शनमपि भवेत्। कैमरा उद्घाट्य एव प्रस्तुतिः अत्र दातव्या। आम्, धन्यवादः। प्रणतिभावै व्याहरामः स्वागतं शुभवन्दनं प्रणतिभावै व्याहरामः स्वागतं शुभवन्दनं शब्दपुष्पै राचरामः शब्दपुष्पै राचरामः श्रीमतामभिनन्दनं प्रणतिभावै व्याहरामः वन्दनं भवन्तो निरतः सदा सुरभारती समुपासने अमृतकामरतावान्मय पयःसागरमन्थने दर्शनं भवतां किमपि दर्शनं भवतां किमपि पुण्योदयस्य निदर्शनं प्रणतिभावै व्याहरामः स्वागतं शुभवन्दनम् अतिथिदेवा वयं हृदयं सभाजनपात्रं विधाय अतिथिदेवा वयं हृदयं सभाजनपात्रं विधाय प्रीतिपूर्वकं
कुङ्कुमक्षतै भावै समं तन्निधाय नयनदीपै वयं कुर्मो नयनदीपै वयं कुर्मो मतिमतां नीराजनम् प्रणतिभावैर्व्याहरामः स्वागतं शुभवन्दनं यथा ज्योतिष्मति जाता निशा शशिना शोभते यथा ज्योतिष्मति जाता निशा शशिना शोभते भवद्भिर्विहिता तथा धन्या सभेयमुमोदते उपकृता कुरुते सतां उपकृता कुरुते सतां भवतां गुणगण कीर्तनम् प्रणतिभावैर्व्याहरामः स्वागतं शुभवन्दनं स्वागतं शुभवन्दनं स्वागतं शुभवन्दनं धन्यवादः धन्यवादः भवत्यै अपि। अस्मिन्नेव क्रमे उत्तरप्रदेश संस्कृत संस्थाने याः कापि योजनाः प्रचलन्ति तासां सर्वासां योजनानाम् इतिवृत्तं संक्षेपेण उदितुम् अहं सादरं निवेदयामि संस्थानस्य समन्वयकं दिव्यरञ्जन महोदयम्। दिव्यरञ्जन महोदय। संस्कृतमातरम् अत्र उपस्थिताः अद्यतनसत्रस्य सम्माननीयाः प्रेरकाः आचार्याः केशवचैतन्यशास्त्रीवर्याः अथ च संस्थानस्य समेपि सम्माननीयाः अधिकारिणः समेपि समन्वयकाः नित्यनिरन्तरं परिश्रमशीलाः समेपि आत्मीयबान्धवाः प्रशिक्षकाः अथ च प्रियांशः सरस्वती साधनतत्पराः समेपि विद्यार्थिनः छात्राः जिज्ञासवः च। यद्यपि भवन्तः समेपि अहं मन्ये संस्थानेन सह परिचिताः वर्तन्ते, पुनरपि संस्थानस्य किं लक्ष्यं कानि कार्याणि संस्थानमाध्यमेन भवन्ति तेषां किञ्चित् संक्षेपेण विवरणम् अहमत्र प्रस्तौमि। दिसम्बर अयं मासः कदाचित् 1976 तमे वर्षे दिसम्बर मासे एव संस्थानस्य स्थापना जाता आसीत्। तदा आरभ्य संस्थानस्य एकमेव लक्ष्यं यथा नाम उत्तरप्रदेश संस्कृत संस्थानं संस्कृतभाषायाः प्रचारप्रसारः। संस्कृतभाषा अस्माकं दैनन्दिनी भाषा भवतु, व्यवहारिकी भाषा भवतु इति धिया संस्थानं सदैव कार्यं करोति। तत्र नूनमेव भवन्तः समेपि सहायकाः। भवतः विना कदाचित् एतानि सर्वाणि कार्याणि न भवेयुः एव। तत्र यथा भवन्तः कार्याणि पश्यन्ति, यथा एषा एव एका योजना अस्ति, ऑनलाइन संस्कृत भाषा शिक्षण कक्षा। अनया योजनया समेपि स्वस्थानं स्वानुगुणं स्वसमयानुगुणं स्वसौविध्यानुगुणं समयं चित्वा संस्कृत भाषां पठन्तः सन्ति। लक्ष्यं तदेव कि अस्माकं या भारतस्य भाषा अस्ति, भारतस्य मुख्या भाषा यदि कश्चित् प्रश्नं पृच्छति चेत् उत्तरम् एकमेव कि संस्कृतमेव।
इयमेव भाषा अस्माकं दैवीयगिरापि वर्तते। तो इमां गिरां समेपि पठेयुः एतमेव लक्ष्यम् आधृत्य तत्र संस्थानमाध्यमेन ऑनलाइन कक्षाः सञ्चाल्यन्ते। तत्र प्रतिमासं 20 दिवसात्मिका एषा कक्षा न केवलं भारतात् अपितु विदेशादपि छात्राः ऑनलाइन माध्यमेन संस्कृतं पठन्तः सन्ति। तथैव ये लघवः बालाः सन्ति तेषु संस्कृतं प्रति श्रद्धां जागरयितुम् उत्साहं जागरयितुं प्रोत्साहनाय अस्माकम् एका योजना वर्तते, गृहे गृहे संस्कृतम् इति योजना। एषा योजना सम्पूर्णेऽपि उत्तरप्रदेशे प्रायः सर्वेष्वपि जनपदेषु प्रचलति। तत्र प्रायः योजना अंतर्गते कक्षाः विद्यालयेषु प्रचलन्ति, संस्कृत भाषां पठन्तः सन्ति। तथैव ये छात्राः संस्कृत विषयम् आधृत्य यूपीएससी परीक्षां लिखितुम् इच्छन्ति तेषां कृते अपि अत्र व्यवस्था वर्तते। निःशुल्कतया कक्षाः सञ्चाल्यन्ते। तेपि अत्र संस्थानमाध्यमेन सञ्चालितायां कक्षायां पठित्वा यूपीएससी परीक्षां लिखन्ति, अथ च के बहवः उत्तीर्णाः। पुनश्च अस्माकं संस्कृतस्य ग्रन्थाः संस्कृतेन हितविद्याः सुरक्षिताः भवेयुः, निरन्तरं नैरन्तर्येण अग्रे गच्छेयुः। एतदर्थम् अन्याः अपि ऑफलाइन माध्यमेन योजनाः प्रचलन्ति, यथा योग प्रशिक्षणं, ज्योतिष प्रशिक्षणं, पौरोहित्य प्रशिक्षणं, एतादृशाः योजनाः प्रचलन्ति। एताः सर्वापि योजनाः सम्पूर्णेऽपि उत्तरप्रदेशे ऑफलाइन माध्यमेन। तथैव ये छात्राः सन्ति तेषां प्रोत्साहनाय वर्षे एकवारं अस्माकं सम्पूर्णेऽपि उत्तरप्रदेशे छात्राणां कृते बहवः प्रतियोगिताः आयोजिताः भवन्ति। तथैव ये अस्माकं विद्वांसः सन्ति येषां सततप्रयासेन वयं सफलाः भवामः, तेषां सम्माननकार्यक्रमः, गुरूणां वन्दनकार्यक्रमः, संस्कृतपत्रपत्रिकाणां प्रकाशनं, पुस्तकानां प्रकाशनम्, एतादृशानि बहूनि कार्याणि संस्थानेन क्रियन्ते। तत्र केवलं निवेदनमेव, यद्यपि भवन्तः समेपि तत्र सहायकाः सन्ति, सहायकाः भवन्ति एव, पुनरपि संस्थानस्य लक्ष्यमस्ति कि एषा भाषा अस्माकं व्यावहारिकी भाषा भवतु, एषा भाषा अस्याः भाषायाः प्रचारः प्रसारः भवतु। एतस्मिन् लक्ष्ये भवन्तः सततं सहायकाः भवन्तु, अन्यानपि प्रेरयन्तु, अन्येषामपि पञ्जीकरणं कारयन्तु, येन ते समेऽपि आगत्य अत्र संस्कृतं पठेयुः, भाषां जानीयुः। भवद्भिः सहपि ते पुनः सम्भाषणं संस्कृते एव कुर्युः। नूनमेव सः कालः, सः समयः गर्वानुभवः भविष्यति। न अधिकं वच्मि, अस्मत् पुरतः अद्यतनसत्रस्य प्रेरकाः सन्ति एव। संस्कृतं किं वा संस्कृते किं ज्ञानम् अस्ति तत्सर्वं विस्तरेण ते अत्र वदिष्यन्ति एव, उपस्थापयिष्यन्ति। केवलम् एतावदेव पुनरेकवारं विनिवेद्य कि भवन्तः समेपि संस्कृतभाषां दैनिकी व्यवहारिकीं भाषां कर्तुं सततं प्रयत्नशीलाः भवन्तु, सहायकाश्च भवन्तु इति विनिवेद्य स्वां गिरां विरमामि। धन्यवादः। भूरिशः धन्यवादाः महोदयाय। अधुना कार्यक्रमस्य अग्रिमे क्रमे उपस्थितानां सर्वेषां स्ववचसा स्वागतं कर्तुं संस्थानस्य प्रशिक्षकं शिवप्रताप मिश्र महोदयम् आकारयामि।
सुप्रताप महोदय। हरि ओम। शिवप्रताप महोदय। नास्ति वा? म्यूट् अस्ति महोदय। अस्तु, अग्रे चलामः। सर्वेषां पक्षतः कार्यक्रमाणां प्रतीक्षा अपि भवति, अतः न अधिकं विलम्ब्य साक्षात् आह्वयामि संस्कृतगीताय स्मिता महोदय। नमो नमः। मम ध्वनि आयाति महोदय? ओम ओम आयाति। आम्, धन्यवादः। गेहे गेहे संस्कृत भाषा, गेहे गेहे संस्कृत भाषा, भवतात् पुनरपि वाणी गेहे गेहे संस्कृत भाषा, राष्ट्रकुलानां धर्मधराणां ज्ञानवतां कल्याणी, गेहे गेहे संस्कृत भाषा। दिव्यगीताया इमं सन्देशसारं श्रूयतां, कर्मभोगो निश्चिता सत्कर्मणा पथि गम्यतां, गेहे गेहे संस्कृत भाषा। दिव्य भारतवर्षमेतत् लोककल्याणे रतं, धर्ममोक्षार्थाभिकामानां प्रयासे प्रेरितं, गेहे गेहे संस्कृत भाषा। भवतात् पुनरपि वाणी गेहे गेहे संस्कृत भाषा। भ्रातृभावो दृश्यतामिह भारतीये जीवने, सन्तु सर्वे संवर्धने। भ्रातृभावो दृश्यतामिह भारतीये जीवने, सन्तु सर्वे प्राणिनः सुखिनः सदा संवर्धने, गेहे गेहे संस्कृत भाषा। भवतात् पुनरपि वाणी गेहे गेहे संस्कृत भाषा। हिन्दुदेशे वीरपुत्रैः पुण्यपुरुषैर्भूयताम्, मता सत्कथा सङ्गीयताम्। हिन्दुदेशे वीरपुत्रैः पुण्यपुरुषैर्भूयताम्, न्यायकरुणा प्रेम समता सत्कथा सङ्गीयताम्, गेहे गेहे संस्कृत भाषा। भवतात् पुनरपि वाणी राष्ट्रकुलानां धर्मधराणां ज्ञानवतां कल्याणी, गेहे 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 संस्कृत भाषा। धन्यवाद। नमो नमः। धन्यवादः महोदयाय। अधुना गीतात् परं वयं अग्रिमे क्रमे अनुभवकथनं शृणुमः। अनुभवकथनाय अहम् आकारयामि मीना सुरेश मिस्त्री महोदयां। मीना महोदये। नमस्ते सर्वेभ्यः। अहं मीना अस्मि। अहं पुणेतः अस्मि। गत सार्धवर्षद्वयतः अहम् उत्तरप्रदेश संस्कृत संस्थानतः संस्कृतं प्रतिमासं पठामि। पूर्वं संस्कृतस्य किमपि ज्ञानं नासीत्, किन्तु अत्र पठित्वा अद्य अहं संस्कृतं वक्तुम् अपि शक्नोमि। बहुभ्यः शिक्षकेभ्यः अत्र अहं पठितवती। स्तरद्वयोः अहं पठितवती। इदानीं प्रतीक्षा अस्ति तृतीयस्तरस्य।
उत्तरप्रदेश संस्कृत संस्थानस्य कृते किं बहु बहु कृतज्ञता अस्ति। गृहं स्थित्वा एव जनाः अत्र संस्कृतं पठितुं शक्नुवन्ति। एतस्य मुख्यं कारणम् अस्ति दिनानि कक्षा प्रचलन्ति। एतदेव तस्य मुख्यं कारणम् अस्ति। उत्तर प्रदेश संस्कृत संस्थानस्य कृते बहु कृतज्ञतां दर्शयामि। धन्यवादः। धन्यवादः भवत्यै अपि। गीता सुगीता कर्तव्या। गतमासे वयं गीता जयन्तीं समाचरितवन्तः। अस्याः गीतायाः ध्यानश्लोकं श्रावयितुम् अहं राजलक्ष्मी महोदयाम् आह्वयामि। राजलक्ष्मी। सर्वेभ्यो नमो नमः। गीता ज्ञान श्लोक। जस्ट ए मिनिट। सर्वेभ्यो नमो नमः। गीता ज्ञान श्लोकम्। ओम पार्थाय प्रतिबोधितां भगवता रायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारते अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्ददामि भगवद्गीते भवद्देशिनीम्। नमोऽस्तु ते व्यास विशाल बुद्धे फुल्लारविन्द यातपत्र नेत्रे येन त्वया भारत तैलपूर्ण प्रपन्न पारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। सर्वोपनिषदो गावो दोग्धा गोपालनन्दनः पार्थो वत्स सुधीर्भोक्ता दुग्धं गीतामृतं महत्। वसुदेवसुदं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। भीष्मद्रोणतटा जयद्रथजला गान्धारी नीलोत्पला शल्यग्राहवती कृपेण वहिनी कर्णेन वेलाकुला अश्वत्थाम विकर्णघोरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवार्णवनदी कैवर्तक केशवः पाशापाराशर्यवच सरोजमवलं गीतार्थगण्डोत्कटं नानाख्यानककेशरं हरिकथा सम्बोधना बोधितम्। लोके सज्जन पेपीयमानं मुदा भूयात् भारत पंकजं कलिमल प्रध्वंसनं श्रेयसे। मूकं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं। यं ब्रह्मा वरुणेन्द्र रुद्रमरुतः स्तुवन्ति दिव्यैस्तवैः वेदैः साङ्गक्रमोपनिषदैः गायन्ति यं सामगः ध्यानवस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुसुरगणा देवाय तस्मै नमः। इति ज्ञान गीता ध्यानं। धन्यवादः। धन्यवादः भवत्यै अपि। गीताध्यानश्लोकात् परं पुनः अनुभवकथनाय अहम् आह्वयामि बालाश्रीरमण महोदय। बालाश्रीरमण महोदय अस्ति वा? बालश्रीरमण महोदय अस्तु, अग्रे चलामः। अनुभवकथनाय पुनः अरुण महोदयम् आकारयामि। अरुण तिवारी महोदय। नमो नमः। सर्वेभ्यो नमो नमः। मम नाम अरुणः। अहं प्रयागराजतः अस्मि। अहं सेवानिवृत्त रेलवे अभियन्ता अस्मि। मम आयु इदानीं 77 अस्ति। अहं संस्थान
द्वारा संचालित ऑनलाइन कक्षायाः छात्रः अस्मि। अस्याः संस्कृत कक्षायाः सूचना मया अन्तर्जाल माध्यमेन प्राप्ता। अहं संस्थानस्य आभारी अस्मि। संस्कृतं न केवलम् एका भाषा अस्ति, अपितु अस्माकं संस्कृतिः अस्ति। ऑनलाइन कक्षा माध्यमेन वयं वर्ण, माहेश्वर सूत्र, धातु, लकार, प्रत्ययः इत्यादिषु विषयेषु पठामः। जब घट दश जब घट दश कफ छट छट तव कपय शश शश सर हल इत्युक्ते शंकर भगवानस्य डमरुतः अभवत्। एकः श्लोकः अस्ति, नित्यावसाने नवराज नटराज नित्यावसाने नटराज राज ननादडक्काम नव पंचवारम् उद्धर्तु कामः ज्ञानादित् सिद्धान् एतद्विमर्शे शिवसूत्रजालम् इति कथ्यते। माहेश्वर भगवानस्य डमरू संक्षेपेण एव वदतु। आं महोदय, संक्षेपेण एव वदतु, समयः न अधिकः अस्ति। ऑनलाइन कक्षायाः कक्षा बहु आनन्देन भवति। शिक्षकाणां पाठनं शैली अपि अत्यन्त मधुर, अधिकं संस्कृतं ज्ञानं इच्छामि इति उक्त्वा अहं विरमामि। धन्यवादः। बहु संक्षेपेण उक्तवान्। अस्तु महोदय, म्यूट् करोतु कृपया। अस्तु, पुनः अनुभवकथनाय अन्तिमे सञ्जीवनी गोरे महोदयां श्रुत्वा वयं साक्षात् चलामः। अतिथि महोदयं साधु। आं महोदय, नमो नमः। सर्वेभ्यो नमो नमः। हरि ओम्। मम नाम संजीवनी गोरे। अहं महाराष्ट्रराज्यस्य कोल्हापुरनगरे निवसामि। आरम्भे अहम् उत्तरप्रदेशसंस्कृतसंस्थानस्य कृते धन्यवादं करोमि। अहम् 1 वर्षात् पूर्वं संस्कृतपठनार्थम् उत्तरप्रदेशसंस्कृतसंस्थानस्य सम्भाषणकक्षायां प्रवेशं कृतवती। प्रारम्भे अहं किमपि ज्ञातुं वक्तुं च न शक्नोमि स्म। महोदया यत् पाठयति तत् केवलं श्रुत्वा अध्ययनं करोमि स्म। किन्तु कक्षायां बहु सम्यक्तया महोदया सर्वेभ्यः बहु सम्यक्तया पाठयति, बोधयति च। अतः अहं संस्कृतभाषायां किञ्चित् सम्भाषणं कर्तुं, कथाः पठितुं, वाक्यानि रचयितुं, गीतानि गातुं च शक्नोमि। अहं संस्कृतपठनेन बहु आनन्दं प्राप्नोमि। अहं संस्कृतपठनेन बहु आनन्दं प्राप्नोमि। अतः इतः परम् अहं निश्चयेन अधिकतया संस्कृताध्ययनं कर्तुं प्रयासं करिष्यामि। उत्तरप्रदेश संस्कृतसंस्थानं संस्कृतशिक्षणस्य बहु सम्यक्, समीचीनम्, उत्तमं च कार्यं कुर्वन् अस्ति। एतेन माध्यमेन अस्माकं कृते लाभाः भवन्ति। अस्माकं कर्तव्यम् अस्ति यत् अस्माभिः संस्कृतस्य प्रसाराय कार्यं करणीयम्। सम्प्रति अहम् अधिकाधिक जनान् संस्कृतस्य अध्ययनं, प्रसारं च कर्तुं वदामि। पुनः एकवारम् उत्तरप्रदेश संस्कृत संस्थानस्य कृते बहु धन्यवादः
धन्यवादाः व्याहरामि। जयतु संस्कृतं, जयतु भारतं। धन्यवादः। धन्यवादाः भवत्यै अपि। अधुना साक्षात् नादिकं विलम्ब्य समायातः आरम्भतः अस्माभिः प्रतीक्ष्यमाणं विनिवेदयामि। संस्कृतस्य रक्षणाय अस्माभिः किं किं करणीयम् इत्यस्मिन् विषये मार्गदर्शनं प्रददातुम् अतिथिवर्यं श्री क्षम्यतां महोदयमहम् अतिथि महोदयमहम् आकारयामि, सादरं प्रार्थयामि च। हरि ओम् अतिथि महोदय। हरि ओम् हरि ओम्। स्वागतम। ध्वनि आयाति? ओम ओम। अस्तु। ओम श्री गणेशाय नमः। ओम श्री सरस्वत्यै नमः। ओम श्री गुरुभ्यो नमः। ओम सहना भवतु, सहनौ भुनक्तु, सह वीर्यं करवावहै, तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। ओम हरि ओम। हरि ओम। उत्तर प्रदेश संस्कृत संस्थानेन सञ्चाल्यमानानां संस्कृत भाषा कक्षायाम् अत्र अहम् आगम्य अतीव हर्षम् अनुभवामि। अत्र ये उपस्थिताः मान्यजनाः सन्ति तेषां कृते सादरं नमस्कारं व्याहरामि। मुख्यरूपेण डॉक्टर स्तुति गोस्वामी भगिन्यै नमस्कारः यत् मह्यम् आवाहितं प्रातःकाले एव संस्कृत सेवा कृते यत् संस्कृत उत्तर भारती संस्कृत संस्थानं करोति तत् अतीव पुण्याय भवति। शास्त्रे अपि उक्तमस्ति नौसोऽस्ति प्रत्यये लोके यः शब्दाद् अनुगमात् ऋते अनुविद्धि विद्धम् इदं ज्ञानं सर्वं शब्देन भासते। प्रत्ययः इत्युक्ते यद् वस्तु कर्म, ये कर्माणि सन्ति ते शब्देन विना ज्ञानं संभवं न भवति। अस्य शब्दस्य अयम् अर्थः इति ज्ञानं शब्देन एव संभवो भवति। शब्दज्ञानम् अपि तत्र केचन शब्दाः साधु शब्दाः सन्ति, केचन शब्दाश्च असाधवः शब्दाः सन्ति। असाधवः शब्दः उच्चारणेन दोषः आयाति, एवं च साधवः शब्दाः उच्चारणेन पुण्यं लाभो भवति। अपि तत्र शास्त्रे वदन्ति वाचाम् एव प्रसादेन लोकयात्रा प्रवर्तते। वाचाम् एव प्रसादेन इत्युक्ते अस्माकं वाणी एव अस्माभिः अधोगति उत स्वर्ग इत्यादि लोके यत् गन्तव्यम् अस्ति वाणी उच्चारणेन एव भवति। यदि वयं सम्यक् संस्कृतं वाणीं वदामः तर्हि वयं पुण्यलाभेन उच्चगति प्राप्तुं शक्नुमः। परन्तु सा एव वाणी यदि अशुद्धरूपेण वदामः सा वाणी अधोगत्यै भवति। अतः संस्कृतम् इत्यत्र एव संस्कारितं शब्द ये सन्ति तेषाम् उच्चारणं भवति। संस्कृत उच्चारणेनैव तस्य वाक्यव्यवहारेणैव अस्माकं पुण्यलाभः भवति। अतिरिक्त तत्र किमपि तपस्या पूजा भजन इत्यादि कार्यं करणीयं तु अस्ति, परन्तु यदि न कोऽपि करोति तदापि तेषां कोऽपि दोषः न भवति, यतोहि सः संस्कृतेन वदति। अतः संस्कृतपठनं
एव पुण्यस्य लाभ अर्जनं भवति आध्यात्मिकदृष्ट्या। इदानीमेव दिव्यरञ्जन महोदयेन यत् संस्कृत संस्थानं किं किं कार्यं कुर्वन् अस्ति इति श्रावितं। तत् आन्लैन् माध्यमेन संस्कृतपाठनं 20 दिनपर्यन्तं भवति। तद् एवं च श्रुत्वा अतीव हर्षम् अनुभवामि यत् गृहे गृहे संस्कृतं बालकानां कृते चालयन्ति, एवं च ग्रन्थान् अपि पाठयन्ति ये संस्थाः। तेषां बहु शुभकामना। एवं च अग्रे सर्वे जनाः तेषाम् उद्देश्य च आसीत् यद् उक्तं गृहे गृहे संस्कृतम् एवं च संस्कृतभाषा अस्यां व्यावहारिकभाषा भवेयुः इति तेषाम् आशयः आसीत्। तत् श्रुत्वा अतीव हर्षम् अनुभवामि। अद्य अहम् अपि किमपि संस्कृतभाषायां कृते यत् मम दक्षिणारूपेण किञ्चित् दातुम् इच्छामि, तत्र गीतायां माध्यमेन अहं वदामि। यतोहि इदानीमेव गीता ध्यानश्लोकं श्रुतवन्तः भवन्तः यत् गीता सुगीता कर्तव्या किमन्यैः शास्त्रविस्तरैः। अन्यैः शास्त्राणाम् आवश्यकता नास्ति यदि सम्यक् रूपेण गीता पठितं भवेत्। तस्य कृते अपि संस्कृतं तु आवश्यकता भवति एव। संस्कृतं यदि सम्यक् रूपेण जानन्ति तर्हि गीता सम्यक् रूपेण पाठं भवन्ति। अहमपि वाराणसीस्थः अस्मि। मम गृहं पूर्वं तु नेपाल आसीत्, परन्तु इदानीम् अहं वाराणस्याम् अस्मि। वाराणसी उत्तरभारते अधिकम् अशुद्धि भवति उच्चारणस्य कृते। अद्य अत्र दक्षिणभारतीयाः अस्मान् वदन्ति उत्तरभारतीयाः सम्यक् रूपेण उच्चारणं कर्तुं न शक्नुवन्ति इति। तस्य कृते अस्माभिः किञ्चित् सम्यक् रूपेण उच्चारणं भवेत् इति मम शिक्षकाणां कृते एवं च पाठकानां कृते तत्र अतीव तत्र किं भवेत् प्रार्थना अस्ति। प्रार्थना कर्तुं शक्नोमि, यतोहि त्रिशकारम् एव सम्यक् रूपेण उच्चारणं न भवति। तस्य कृते तत्र उच्चारणस्थानानां बोधं सम्यक् रूपेण भवेत्। एवं च उच्चारणसमये सम्यक् रूपेण उच्चारणं भवेत्। बहवः ज्ञानिनः सन्ति, आचार्याः सन्ति, तेषामपि उच्चारणम् अस्माकम् उत्तरभारते तावत् शुद्धिभावेन न आयाति। तस्य कृते किमपि कार्यम् अस्माभिः कर्तव्यं भवति। यतोहि अहमपि उत्तरभारतीय अस्मि। यद् अहं दक्षिणभारते आगतवान् तस्मिन् समये तत् मया श्रुतं, तद् अनुभवम् अहं भवतः समीपे वदामि। गीता सुगीता कर्तव्या। अहम् अस्य कृते वदामि, गीता सुगीता कर्तव्या किमन्यैः शास्त्रविस्तरैः। तर्हि गीतायां मुख्यरूपेण प्रथम अध्यायतः 18 अध्यायपर्यन्तम् अहं तु एक साधकः अस्मि, ब्रह्मचारिणा अस्मि। तर्हि मम कृते सांसारिक दुःखनिवृत्ति एवं च परमानंद सुख प्राप्ति इति तत्र मुख्यरूपेण आशय अस्ति गीतायाः। शास्त्रे अपि वदन्ति आत्यन्तिक दुःखनिवृत्ति एवं च परमानंद अवाप्ति। आत्यन्तिक दुःखनिवृत्ति इत्यस्य अभिप्राय एवम् अस्ति यत् अज्ञानवशजन्य
यत् अज्ञानवशजन्यं दुःखम् अस्ति, शारीरिक दुःखं, मानसिक दुःखम् एवं च बौद्धिक दुःखम्। शारीरिक दुःखं यदि व्याधयः इत्यादयः आगच्छन्ति, मानसिक दुःखम् एवं च बौद्धिक दुःखम् अहङ्कारस्य कृते यत् अहम् एवम् अस्मि, मम नाम एतत् अस्ति, मम नाम केशव अस्ति, एतत् कृते मम स्वस्य उपाधि अस्ति। अर्जुनस्य अपि स्वस्य उपाधि आसीत्। तस्मिन् समये सः सम्यक् रूपेण कर्तव्य कर्तुं न शक्नोति। वयमपि यदि उपाधि अस्माकम् उपाधि स्वीकुर्मः तर्हि स्वस्य कार्यं कर्तुं न शक्नुमः। कार्ये अनन्तरं तस्य कर्ता अहं भवामि। तर्हि भगवान् श्रीकृष्ण वदति यत् कार्यस्य कर्ता न भवतु, कार्यस्य कर्ता न भवतु, तर्हि किं भवतु? कर्मयोगी भवतु। कर्म एवं च कर्मयोगी तत्र अनन्तरम् एवं विद्यते यत् कर्मकर्ता तस्य पुण्य पाप फल एवं च दोष इत्यादिकं स एव भुज्यते। परन्तु यदि यः कार्यम् ईश्वरेण कारयति, अहं तु कारणम् अस्मि, करण, भवन्तः जानन्ति एव सप्त विभक्तयः सन्ति। कर्ता स्वतंत्र भवति, स्वतंत्र कर्तुः यत् अत्यन्तम् इष्टतमं भवति सः कर्म भवति। कारणं तु कर्ता द्वारा यत् साधनम् उपयुज्यते तत् कारणं भवति। एवं च ईश्वरस्तु कर्ता, अहं तु तस्य कारणम्। यदि एवं प्रकारेण व्यवहार जीवने भवेत् तर्हि तत्र कोऽपि लाभहानि इत्यादयः दोषान् ये आयान्ति तेषां कृते अस्माकं किमपि चिन्ता न भविष्यन्ति। अस्य मुख्य कारणं किम् अस्ति? भगवान् वदति मोह एव अस्य कारणं। मोह आसक्ति एव अस्य मुख्य कारणं भवति। मोह कुतः आयाति? मोह राग द्वेषतः आयाति। किञ्चित् वस्तु अस्माकं समीचीनं प्रतिभाति, तत्र रागः भवति। किञ्चित् वस्तूनि अनुचितं प्रतिभाति, तत्र द्वेषः भवति। राग द्वेष अनन्तरं रागद्वेष कुतः आयाति? रागद्वेष तु अविद्यायाः आयाति। अविद्यायाः यत् अहम् एवं अस्मि, मम शरीरम् अस्ति इत्याकारक अभिमानवशात् एव अज्ञानम् आयाति। तस्मात् रागद्वेषवशात् मोह आयाति। मोहादेव संपूर्ण दुःखम् आयाति। अतः अर्जुनाय प्रति संपूर्ण गीता उपदेशं भगवान् दत्तवान्। तदनन्तरं अर्जुनाय अपृच्छत्, भवान् किञ्चित् ज्ञातम् उतः न? अर्जुन वदति, नष्टो मोहः स्मृतिः लब्धा त्वत्प्रसादात् मया अच्युत स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव। मम मोह नष्ट। यदा अस्माकं मोह नष्ट भविष्यति, यस्मिन् क्षणे मोह नष्ट भविष्यति तदा वयं सर्वे अपि कर्मयोगी भविष्यामः। यावत् पर्यन्तं मोह अस्ति अस्माकं मनसि तावत् पर्यन्तं दुःखस्य नाशमपि न भविष्यति। यत् किमपि अहं करिष्यामि तत्र दुःखमेव अस्ति। शुभं कार्यम् अशुभं कार्यं वा शास्त्रकृते उद्देश्यं किम् अस्ति तत्र
मुख्यरूपेण चिन्तनीयं भवति। शास्त्रस्य कृते शुभम अशुभम किमपि न भवति, मम उद्देश्यं किम् अस्ति। गीताया एवमपि उपदेशमस्ति। कर्तरि वैद्य एवं च दस्यु कृते तत्र पापं भवति, वैद्य कृते पुण्यं भवति। जनान् सैनिकाः मारयति, एवं च ये आतंकवादिनः सन्ति ते अपि मारयन्ति। परन्तु आतंकवादी पापं करोति, सैनिकः पुण्यं करोति। अतः अहिंसा परमो धर्म, सत्यं वद धर्मं चर, सत्यं वद धर्मं चर इत्यत्र सत्यं कुत्र वक्तव्यं तत्रापि शास्त्रेण उक्तम् अस्ति। अप्रियं सत्यं मा वद। अप्रियं सत्यं यदि उक्तेन यस्य कस्यापि तत्र क्षति भवेयुः, तत्र सत्यं न वक्तव्यम्। अतः एव भगवान् वदति गहना कर्मणो गति, कर्मणो गति गहनः। वयं एतत् पुण्यम् अस्ति एतत् पापम् अस्ति तद् वक्तुं न शक्नुमः, परन्तु यदि सम्यक् रूपेण अस्माकम् उद्देश्यं किम् अस्ति, अस्माकं मनसि विचारं किम् अस्ति, तत्र आङ्ग्लभाषायाम् एकः शब्दः अस्ति इंटेंशन। सो मम उद्देश्यं किम् अस्ति, इंटेंशन, एवं प्रकारेण तत्र व्यवहारः कर्तव्यः भवति। अतः सम्यक् रूपेण अस्माकं मोहः नष्टः भवेत्, तर्हि यदि इच्छा तो भवति एव, सर्वेषां कृते इच्छा अस्ति, तर्हि इच्छायाः निवृत्ति कथं भवेत्। इच्छाया निवृत्ति कदापि न भविष्यति। तर्हि इच्छाया किं भवेत्, इच्छाया उपरि रूपेण महान् इच्छा जागर्तव्यं भवति। तत्र महान् इच्छा किम् अस्ति, यदि भक्ति रूपेण ज्ञातुम् इच्छति चेत् भगवत् प्राप्ति महान् इच्छा एवमेव अस्ति। एवं च ज्ञान रूपेण मोक्ष रूप इच्छा अस्ति। तत्र मोक्ष अपि शास्त्रे क्रमिक मोक्ष, सद्यो मुक्ति, क्रम मुक्ति। एवं च वेदांत शास्त्रे तो एक मुक्ति अस्ति, जीवन मुक्ति। जीवन मुक्ति संस्कृत भाषाया ये जानन्ति, जीवन जीवतः एव मुक्तिं प्राप्नोति, मरणानन्तरं न। अहं जीवामि परन्तु अहं मम मन बुद्धि अहंकार इत्यादयः परे कृत्वा ये मन बुद्धि अहंकार इत्यादीनां ये विचार ये विकृति सन्ति, विकृतयः सन्ति, तेषाम् अहं न इत्याकारक बुद्धि भवति चेत् जीवतः एव व्यक्ति मुक्तिम् आप्नोति इति तत्र शास्त्रे चर्चा विद्यते। अस्तु, तर्हि श्रीमद्भगवद्गीता सम्यक् रूपेण पठन्ति चेत् एवं च तेषाम् एकांश श्लोकानां कृते यदि सम्यक् रूपेण चिन्तनं भवति, तर्हि एवं प्रकारेण मोहस्य मुख्यरूपेण नाशः भवति। केवलं सांसारिक सुखाय एव न, एक बार पिछा ले छोड़ो, मुझे 10-15-20 दिन बाद से भवति। बोलो घंटी उठा भैया जल्दी से। उषा महोदय कृपया म्यूट भवतु।
सम्यक्। महोदय भवान् म्यूट् अभवत्। महोदय म्यूट् महोदय अभवत्। म्यूट् अस्ति। हरि ओम् महोदय केशव म्यूट् अस्ति। म्यूट् अस्ति। म्यूट् अस्ति महोदय। कमल महोदय भवान् म्यूट् मध्ये अस्ति। क्षम्यताम्। सर्वोपनिषदो गावो दुग्धा गोपालनंदनः पार्थो वत्स सुधीर भोक्ता दुग्धम गीता अमृतम महत्। सो गीतायाः ज्ञानं किमस्ति? उपनिषदः सारमेव अस्ति। गावरूपेण उपनिषद् सन्ति। एवं च दुग्धा गोपालनंदन, गोपालनंदन इत्युक्ते भगवान् श्रीकृष्ण तत्र दुग्ध एकमस्ति न तत्र सम्पूर्णं गीताम् अपठत्। तर्हि पृच्छति गुरवः सम्यक रूपेण तत्र भाषायाम् उक्तं, गुरुजी मैंने अच्छे से गीता पढ़ लिया है, मुझे गीता के बारे में सब समझ में आ गया है, परंतु आपने बोला सर्वोपनिषदो गावो दुग्धा गोपाल नंदन, ये दो गधे कौन थे? दो गधे कौन थे? गुरु वदति एका भवान् एका च अहं, भवते अहं पाठयामि यद् गीता। अस्य तात्पर्यम् एवम् अस्ति, संस्कृत सम्यक् रूपेण ज्ञानं न भवति तर्हि तत्र दो गधा आगच्छति, दो गधा। परन्तु सम्यक् रूपेण यदि ज्ञानं भविष्यति तत्र दो गधा नास्ति, दुग्धा। दुग्धा इत्यनेन दोहनकर्ता गोपालनन्दन भगवान् श्रीकृष्ण दुग्धा अस्ति। केवल दुग्धा मात्रेण गौमात्रेण दोहनं संभव न भवति यदि वत्स न स्यात्। वत्स कः अस्ति? पार्थः। अर्जुन वत्स अस्ति। भोक्ता के जनाः? सुधी सुधी सुधयः। सुधयः भोक्ता, सुधीर् भोक्ता। भोक्तारः सुधयः सन्ति। सुधी शब्द एकवचनम् अस्ति, अतः भोक्ता सुधी। सुधयः स्यात् भोक्तारः, भोक्तारः सुधयः सन्ति। पार्थो वत्स सुधीर् भोक्ता दुग्धम गीता अमृतम महत्। गीता रूपेण यत् अमृतम अस्ति तद् दुग्धम सुधी जना भोक्ताः सन्ति, आनन्देन अनुभवन्ति। अस्तु तर्हि बहु श्लाघनीय कार्याणि कुर्वन्तः सन्ति, अतः धन्यवादः मह्यं यत् अवसरं दत्तवन्तः। सर्वेषां कृते नमो नमः। पुनः पुनः धन्यवादः व्याहरामि। हरि ओम्। ओम शान्तिः शान्तिः शान्तिः। संस्कृतस्य रक्षणाय यदपेक्षितं तस्मिन् विषये स्वेन वचसा अस्मान् सनाथितवते, संस्कृतस्य वैशिष्ट्यं प्रतिपाद्यं मार्गप्रशस्ती कृतवते वक्तृमहोदयाय सादरं धन्यवादान् वितनोमि। भवता प्रदत्तेन मार्गदर्शनेन धन्याः वयम्। अधुना समागतेभ्यः धन्यवादान् व्यवहर्तुं तावतहं प्रशिक्षिकां श्रीमतीं दीपमाला तिवारी भगिनीम् आह्वयामि। दीपमाला महोदये। हरि ओम्। श्री नमो नमः। हरि ओम्। हरि ओम्। हरि ओम्। हरि ओम्। वदतु महोदय।
गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवामभागम् नारायणप्रियमनङ्गमदापहारम् वाराणसीपुरपतिं भज विश्वनाथम् वाराणसीपुरपतिं भज विश्वनाथम्। श्रीभ्यो नमः। उत्तर प्रदेश संस्कृत संस्थानेन ऑनलाइन प्रशिक्षण पाठ्यक्रम निर्माण योजनायाः अंगत्वेन संचालितानां प्रथम द्वितीय स्तर संस्कृत भाषा शिक्षण कक्षाणां माध्यमेन प्रेरणासत्रं समाचर्यते। तस्य अंतर्गते आयोजिते अस्मिन् कार्यक्रमे भवतां सर्वेषाम् अपि हार्दं स्वागतम् अभिनन्दनं च। अद्य अस्माकं सौभाग्यं यत् संस्कृतस्य परम विद्वांसः अस्मन्मध्ये ते महोदयाः आध्यात्मिक नेता अद्वैत वेदान्तस्य समर्थकरूपेण समलङ्कृताः। अद्यस्मिन् प्रेरणासत्रे महोदय युष्मान् संस्कृत संवर्धनाय कापि प्रेरणा दत्ता वयं सर्वे तं मार्गम् अनुसरिष्यामः इति विचिन्त्य संस्कृत संपासकेभ्यः श्रीमन्तः आचार्य केशव चैतन्य शास्त्री महोदयेभ्यः सर्वेषां पक्षतः पुनः एकवारं हार्दं धन्यवादं विज्ञापयामि। सत्रस्य प्रेरणादायकेभ्यः अस्मत् संरक्षकेभ्यः मान्यनिर्देशकेभ्यः श्री विनय श्रीवास्तव महोदयेभ्यः हार्दं धन्यवादं विज्ञापयामि। संस्थानेन सञ्चालितायाः समग्र संभाषण योजनायाः या परिवेक्षकं करोति तस्मै योजना सर्वेक्षकेभ्यः श्री भगवान सिंह महोदयेभ्यः हार्दं धन्यवादं विज्ञापयामि। समग्रे प्रशिक्षणं येषां नेतृत्वे सम्पाद्यते तादृश प्रशिक्षक प्रमुखेभ्यः श्री सुधीष्ट कुमार मिश्र महाभागेभ्यः हार्दं धन्यवादं विज्ञापयामि। योजना समन्वयने कक्षा प्रबन्धने प्रशिक्षक प्रबन्धने च निरन्तरं निरतेभ्यः प्रशिक्षक समन्वयकेभ्यः श्रीमन्तः धीरज मैथाणी महोदयेभ्यः श्री दिव्यरंजन महोदयेभ्यः सुश्री राधा शर्मा महोदयायै इति एतेभ्यः हार्दं धन्यवादं विज्ञापयामि। सत्र संचालने सकत्रवदेभ्यः विष्णु महोदय, शिवप्रताप मिश्र महोदय, डॉक्टर स्तुति महोदया एवं पूजा महोदयाश्च इति एतेभ्यः हार्दं धन्यवादं विज्ञापयामि। अस्मिन् कार्यक्रमे मंगलाचरणं संस्थान गीतिका प्रतिभा प्रदर्शनम् इति एतेषु भागग्रहणं ये कृतवन्तः तेभ्यः शिक्षार्थिभ्यः अन्येभ्यः ये उपस्थितेभ्यः योजनायाः अस्याः प्राणभूतेभ्यः शिक्षार्थिभ्यः अन्य सामाजिकेभ्यः हार्दं धन्यवादं विज्ञापयामि। एवं पौन्यः पुनरेकवारं सर्वेभ्यः सादरं धन्यवादं विज्ञापयामि। सर्वेभ्यो नमो नमः। धन्यवादाः। धन्यवादं वत्यै अपि सादरं धन्यवादः। सत्रमिदं विद्यमानानां भवतानां समुपस्थितिद्वारा सम्पन्नम्। आहारवचनानि विज्ञाय तावत् शान्तिमन्त्राय प्रशिक्षकं विष्णुकुमार पाठकम् आह्वयामि। विष्णुकुमार महोदय। नगरे नगरे ग्रामे ग्रामे विलसतु संस्कृतवाणी सदने जन जन वदने जयतु चिरं कल्याणी। सत्यशील सौंदर्य समीरा
ज्ञान जलागति सारा छल छल कल कल प्रवाहतु दिशि दिशि पावन संस्कृत धारा पावन संस्कृत धारा सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखमाप्नुयात् ॐ शान्तिः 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 सुशान्तिर्भवतु सर्वश्च शान्तिर्भवतु। धन्यवादः सर्वेभ्यः। अस्तु सर्वे गन्तुं शक्नुवन्ति। भूरिशः धन्यवादाः। श्वः पुनः सर्वेषां स्वकीयां कक्षायाम् एव पठिष्यामः लिङ्क् माध्यमेन। येषां केषाञ्चित् अपि या कापि लिङ्क्